ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्रागिवीयप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र अष्टमः पाठः गतपाठः प्रवृत्तः। तस्मिन् अष्टमे पाठे सर्वादौ तावत् वयं तत्र पठितवन्तः प्रियस्थिरस्फिरोर्बहुलगुरुवृद्ध त्रिप्रदीर्घवृन्दारकाणां प्रस्थस्वप्रभङ्घि गर्वर्षित्रब्राघिवृन्दाः इति सूत्रम्। अस्य सूत्रस्य उदाहरणानि तत्र प्रेष्ठः, स्थेष्ठः, स्फेष्ठः, वरिष्ठः, वंहिष्ठः, गरिष्ठः, वर्षिष्ठः, त्रपिष्ठः, द्राघिष्ठः, क्षन्तव्यः, वृन्दिष्ठः इत्यादीनि साधितानि। पक्षे येसुनः प्रवृत्तौ प्रयान्, स्थेयान्, स्फेयान् इत्यादीनि अपि उदाहरणानि साधितानि। तत्र प्रिय, उरु, बहुल, गुरु एते शब्दाः पृथ्वादिगणे अपि भवन्ति। अतः प्रेम इत्यादीनि रूपाणि अपि पक्षे भवन्ति इति तत्र अस्माभिः पठितम्। ततः बहोर्लोको भूजबहोः इति सूत्रम् अग्रे अस्माभिः पठितम्। तत्र बहोः परयोः इमेयसोः लोपः स्यात् बहोश्च भूरादेशः इति तस्य अर्थः दृष्टः। भूमा भूयान् इति रूपद्वयं तत्र साधितं। ततः इष्ठस्य इट्च इति सूत्रम् अग्रे अस्माभिः पठितम्। बहोः परस्य इष्ठस्य लोपः स्यात् इडागमश्च इति तस्य भूयिष्ठः इति उदाहरणं साधितम्। ततः युवाल्पयोः कनन्यतरस्याम् इति सूत्रं पठितम्। एतयोः कनादेशः वा स्यात् इष्ठेयसोः इति सूत्रस्य उदाहरणं दृष्टम्। कनिष्ठः कनीयान् इति रूपद्वयं साधितं। पक्षे यपिष्ठः अल्पिष्ठः इत्यप्रयोगः भवति इति अस्माभिः तत्र दृष्टम्। ततः अनन्तरं विन्मतोर्लुकु इति सूत्रम् अस्माभिः पठितं। विनः मतुपश्चर्लुक् स्याद् इष्ठेयसोः इति तस्य अर्थः दृष्टः। अतिशयेन सृग्विसृजिष्ठः सृजीयान्, अतिशयेन त्वग्वान् त्वचिष्ठः त्वचीयान् इति इमानि च रूपाणि तत्र अस्माभिः साधितानि। तदनन्तरं प्रशंसायां रूपपु इति सूत्रम् अस्माभिः पठितं। सुबन्तात् तिङन्ताच्च नैव प्रशंसायां रूपम् इति तु पठनीयं वर्तते। विन्मतोर्लुक् इति सूत्रं यावदेव अस्माभिः सूत्राणि अत्र पठितानि। गतपाठस्य अन्ते च तत्र व्याख्यायाः पङ्क्तयः इत्थम् आसन्। तत्र त्वचिष्ठ इति त्वग्वच्छब्दादिष्ठनि मतुपोलुकि तन्निमित्तपदत्वभङ्गात् कुत्वनिवृत्तिरिति भावः। एवं त्वचीयान् अतएव ज्ञापकात् आभ्याम् इष्ठन् ईयसुनौ इति एतावान् विषयः तत्र अस्माभिः पठितः। अधुना तत्र अग्रिमः पाठः आरब्धः भवति। एतावता नाम विन्मतोर्लुक् इति सूत्रं यावत् तत्र तद्धितेषु प्रागिवीयप्रकरणस्य अष्टमः पाठः सम्पन्नतां गतः। अधुना नवमः पाठः अस्य प्रकरणस्य तत्र आरब्धः भवति प्रागिवीयप्रकरणस्य। समीचीनं। तत्र
सूत्रम् अग्रे अस्ति प्रशंसायां रूपपु इति। प्रशंसायाम् इति सप्तम्यन्तं पदं भवति, रूपपु इति विधीयमानं प्रथमान्तं च पदं भवति। तत्र प्रकृतसूत्रं प्रति तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्येते अधिकाराः अनुवृत्त्या लभ्यन्ते। ततः तिङश्च इत्यस्मात् पदात् तिङः इत्यपि अनुवर्तते मण्डूकप्लुत् गत्या। व्याख्याता कथयति सुबन्तात् तिङन्तात् चेति मूले पश्यामः। सुबन्तात् तिङन्तात् च इति उक्तम्। नाम इदं सूत्रं शेषपूर्णत्वेन व्याख्यातं वर्तते। नाम यावान् भागः अपेक्षितः तावदेव उक्त्वा अत्र उच्यमानं वर्तते। तत्र अर्थः नाम प्रशंसायां गम्यमानायां सुबन्तात् तिङन्तात् च रूपपि इति प्रत्ययः भवति। ततः व्याख्यात्र उच्यते तिङश्च इत्यनुवृत्तं प्रातिपदिकात् इति च घकाल इति लिङ्गात् इत्यादि लिङ्गात् सुबन्तादिति लभ्यते इति भावः। एवं किल। तत्र सुबन्तादेव तद्धितोत्पत्तिः भवति इति कश्चन सिद्धान्तः अस्माभिः आरम्भादेव श्रूयमाणः वर्तते। ग्रन्थस्य मध्ये तत्र कदाचित् ज्ञापकानि अपि अस्माभिः दृष्टानि। ज्ञापकानि तन्नाम तत्र घकालतनेषु कालनाम्नः इत्येव तत्र एकं ज्ञापकं भवति। एवं किल। नाम तत्र तस्य अर्थः भवति घकालतनेषु परेषु, अर्थात् घ प्रत्यये परतः, घसंज्ञके प्रत्यये परतः, काल प्रत्यये कालशब्दे परतः, तन इति शब्दे च परतः सप्तम्यन्तस्य अलुक् भवति इति उच्यते। तर्हि घ कयोः संज्ञा? तरप्तमपौः संज्ञा। तरप्तमपौ कीदृशौ प्रत्ययौ? तरप्तमपौ तद्धितप्रत्ययौ स्तः। तद्धितप्रत्यये परतः नाम तद्धितप्रत्ययौ एतौ स्तः। अनयोः परयोः नाम एकस्मिन् समये तु एकः एव भवति एकस्मिन् उदाहरणे सप्तम्याः लुक् उच्यमानः वर्तते। तर्हि एतेन एव ज्ञायते यत् सप्तम्यन्तं किमपि आदौ लब्धं, सप्तमी का सुप्, अतः सुबन्तम् आदौ अपेक्षितम् अत्र सप्तम्यन्तं, तदनन्तरं ततः परतः यः तरप् अस्ति आगतः तस्मिन् तरपि परतः अलु उच्यते। तत्र उदाहरणानि अपि अस्माभिः अलुक् प्रकरणे पठितानि वयं जानीमः। समीचीनम्। अतः अयमर्थः सर्वत्रापि लभ्यते। किं? सुबन्तात् तिङन्तात् च। तिङन्तात् च इति तु तिङश्च इति पृथक् सूत्रं कृतं। तिङन्तात् तद्धितोत्पत्तिः न भवति, क्वचित् भवति, यत्र भवति तत्तु उक्तमेव वर्तते, परन्तु सुबन्तात् तु भवति। एवं किल। सुबन्तात् तु तद्धितोत्पत्तिः भवत्येव। तत्र घकालतनेषु इत्यादयः ज्ञापकाः भवन्ति, किञ्च एते ज्ञापकाः भवन्ति। प्रयोजनानि तु इतोपि अस्माभिः बहूनि दृष्टानि सुबन्तात् तद्धितोत्पत्तेः। नाम असुबन्तात् तद्धितोत्पत्तिः नाम मूलप्रातिपदिकात् तद्धितोत्पत्तिः न भवति इति भावः। अस्तु। अग्रे कथयति प्रशंसाविशिष्टे स्वार्थे, नाम इदानीम् अर्थं कथयन् अस्ति, कः अर्थः सूत्रस्य इति। प्रशंसाविशिष्टे स्वार्थे वर्तमानात् तिङन्तात् सुबन्तात् च रूपमिति फलितं, नाम रूपम् इति प्रत्ययः भवति इति अर्थः अत्र उपलब्धः भवति इति भावः। समीचीनम्। अग्रे कथयति उदाहरणं। तत्र मूले
तावत् सुबन्तात् आदौ उदाहरणं प्रदत्तं वर्तते। प्रशस्तः पटुः पटुरूपः इति। नाम यः प्रशस्तः पटुः भवति सः पटुरूपः भवति इति भावः। तदेव प्रशस्तः नाम प्रशंसा यस्य वर्तते तादृशः कश्चन। तर्हि सुबन्तात् अत्र नाम प्रथमान्तात् अत्र रूपप् प्रत्ययः भवति। रूपपः रूप इति अवशिष्यते। पित्करणं तु भिन्नप्रयोजनार्थं स्वरादिप्रयोजनानि तत्र भवन्ति। अस्तु, अग्रे उच्यते प्रशस्तम्। इदानीं तिङन्तात् उदाहरणं दीयते। पचति रूपमिति व्याख्याता तत्र इङ्गितं करोति। पचति रूपमिति मूले उक्तं खलु। प्रशस्तं पचति रूपं कथयति। प्रशस्ता पाकक्रिया नाम तादृशी पाकक्रिया यस्याः प्रशंसा सर्वत्र भवति अथवा सर्वत्र जायते। बहु उत्तमं पचति इत्यस्मिन् अर्थे। एवं किल। ततः अग्रे नाम मूले यावान् विषयः उक्तः वर्तते तस्मिन् सन्दर्भे तु विचारः सम्पन्नः। अग्रे किञ्चित् इतोपि अत्र स्पष्टतायै व्याख्याता कथयन्नस्ति तदपि पश्यामः। अत्र भाष्ये क्रियाप्रधानमाख्यातं द्रव्यप्रधानं नाम आख्यातम् अर्थात् तिङ् एवं खलु। तत् क्रियाप्रधानं भवति। द्रव्यप्रधानं नाम अर्थात् प्रातिपदिकं नामपदं प्रातिपदिकम् एवं खलु यद्भवति तत्तु द्रव्यप्रधानं भवति इति सिद्धान्तितम्। अयं सिद्धान्तः तत्र उक्तः। कथयति पचतो रूपं पचन्ति रूपम् इत्यत्र च न द्विवचन बहुवचने इति। एवं खलु नाम पचतो रूपं तिङन्तात् रूपमपि भवति। तिङन्तात् तत्र सत्यं प्रशंसायां रूपप् इत्येव खलु अस्माभिः पठ्यमानं वर्तते। तिङन्तात् रूपप् यद्भवति तद् मया एवं वक्तुम् इष्टम् अस्ति। नाम एकवचनान्तात् अस्माभिः उदाहरणं दृष्टं तत्र प्रशस्तं पचति एवं खलु। सुबन्तात् तु रूपं दृष्टमेव पटुरूपः इति। परन्तु तिङन्तात् तत्र नाम क्रियाप्रधानम् आख्यातं भवति द्रव्यप्रधानं नाम भवति इति भाष्ये सिद्धान्तितं। तदनन्तरं नाम यदि क्रिया द्विवचनान्ता वर्तते तदा रूपपि सति तत्र द्विवचनत्वं न भवति। अथवा क्रिया यस्मात् रूपः विधीयमानः वर्तते सा बहुवचने अस्ति तर्हि रूपबन्तः प्रयोगः बहुवचनान्तः न भवति। एवं खलु। प्रशस्ते पाकक्रिये इति वक्तुं पचतः इति द्विवचनान्ता या प्रक्रिया वर्तते ततः रूपपि सति पचतो रूपे इति न वक्तव्यं। पचतो रूपम् इत्येव भवति। एवं खलु। एवमेव पचन्ति रूपम् अत्रापि पचन्ति रूपाणि इति न भवति। पचन्ति रूपम् इत्येव भवति। एवं किल। पचन्ति रूपम् इत्यत्र च न द्विवचनं बहुवचने अत्र रूपबन्तात् क्रमशः द्विवचनत्वं बहुवचनत्वं वा न भवति इति भावः। एवं खलु। अग्रे कथ्यते तिङा एव द्वित्वबहुत्वयोः उक्तत्वात्। नाम तिङ् यः वर्तते तेनैव द्वित्वम् अपि च बहुत्वम् अत्र उक्तं भवति। अतः रूपं तु तत्र केवल प्रशंसायाम् एव वर्तते इति भावः। एवं खलु। अतः तत्र रूपबन्तस्य द्वित्वं बहुवचनत्वं नापेक्षितम् इति सिद्धान्त्यते। अग्रे कथयति एकवचनं तु उत्सर्गतः करिष्यते नपुंसकत्वं तु लोकात् इत्यपि भाष्ये स्पष्टं। नाम रूपबन्तस्य एकवचनत्वं यद् वर्तते
क्रियाणां पक्षे तत्र तु उत्सर्गतः सामान्यतः एकवचनमेव करिष्यते, द्वित्वं बहुवचनं न करिष्यते, न च द्विवचनं बहुवचने। तिङा एव द्वित्वबहुत्वयोः नैव अग्रे उक्तम् उत्सर्गतः करिष्यते। नपुंसकत्वं तु लोकात्, रूपबन्तस्य नपुंसकत्वं यद् वर्तते तत्तु लोकात् आश्रित्य, नाम लोके तथा व्यवह्रियते, अतः अस्माभिरपि अत्र लोकादेव नपुंसकत्वम् अत्र व्यवहरिष्यते इत्यपि भाष्ये स्पष्टं। नाम अयं विचारोऽपि तत्र भाष्ये उक्तः वर्तते, समीचीनं। परन्तु सुबन्तात् रूपबन्तस्य विषये अपि अत्र चर्चा कर्तव्या, एवं खलु। तत्र तिङा एव द्वित्वबहुत्वयोः उक्तत्वं भवति खलु इत्युक्तं तिङन्तपक्षे, अतः द्वित्वं बहुवचनम् अत्र न भवति, परन्तु उत्सर्गतः एकवचनत्वमेव भवति इति तिङन्तेभ्यः अयं सिद्धान्तः अस्माभिः ज्ञातः। सुबन्तेभ्यः तर्हि कः सिद्धान्तः इति चेत् प्रशस्तः पटुः पटुरूपः इत्यस्ति खलु। तर्हि तत्र किं सुबन्तेन एकवचनत्वं द्विवचनत्वं बहुवचनत्वं वा न ज्ञायेत? आं सत्यं सत्यं ज्ञायते, परन्तु सुपः तु तत्र स्थितिरेव न भवति, तस्य तु लुक् भवति सुपो धातु प्रातिपदिकयोः। अतः रूपबन्तस्य तत्र यद्यपि प्रत्ययलक्षणं समाश्रित्य संख्याबोधः भवितुमर्हति, परन्तु रूपबन्तस्य नाम प्रातिपदिकात् सुबन्तात् यदि रूपविहितः तत्र द्विबहुत्वे एकत्वं वा भवत्येव। पटुरूपः पटुरूपौ पटुरूपाः एवं रीत्या रूपाणि तत्र वयं वक्तुं शक्नुमः एव, एवं किल। प्रशंसनीयः पटुः पटुरूपः, प्रशंसनीयौ पटुः पटुरूपौ, प्रशंसनीयाः पटवः पटुरूपाः एवं रीत्या। यदि परन्तु तत्र अयं सिद्धान्तः यदि स्यात् तर्हि कथयन्ति स्म व्याख्यातारः भाष्यकाराः वा कथयन्ति स्म, परन्तु तथा नोक्तवन्तः। एवं किल। तथा अत एव न उक्तवन्तः अभिधानं न स्यात्, किञ्च भाष्यसम्मतिरपि न स्यात्। अतः प्रातिपदिकान्तात् रूपपि सति द्विबहुत्वमपि स्यात् इति अहं चिन्तयामि। तिङन्तात् तु रूपबन्तस्य द्विबहुत्वं नास्ति इति अत्र अस्माभिः बुद्धौ स्थापनीयं। भाष्यप्रामाण्यं तत्र प्रदत्तं, विस्तरेण ज्ञानाय तु भाष्यमेव द्रष्टव्यं। परन्तु ईषद्वा अत्र अस्माकम् अस्मिन् विषये स्पष्टता व्याख्यात्रा कृता। यद्यपि कदाचित् सामान्यं रूपं साधयित्वा रूपसिद्धिं कृत्वा एते संशयाः मनसि नापि जायेरन्, परन्तु अत एव व्याख्यानादिकं पठित्वा विविधाः विचाराः ज्ञातुं लभ्यन्ते। अस्माकं कल्पनापरिधेः च तत्र विस्तारो भवति, चिन्तनपरिधेश्च विस्तारो भवति इति एतावान् विशेषः अस्मिन् सूत्रे तत्र भवति। इदानीम् अग्रिमं सूत्रं वयं पठामः। अग्रिमं सूत्रं भवति ईषदा समाप्तौ कल्पद्देश्यदेशीयरः इति। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। सूत्रे अत्र प्रथमं पदं भवति ईषदसमाप्तौ इति। सप्तम्यन्तम् इदं पदं भवति, सप्तमीविभक्तेः एकवचनान्तं भवति। कल्पद्देश्यदेशीयरः इति च द्वितीयं पदं तत्र भवति। तत्र न समाप्तिः असमाप्तिः, ईषत् असमाप्तिः
ईषदसमाप्तिः कर्मधारयः आश्रयणीयः स्यात् इति चिन्तयामि। कश्चन विशेषः स्यात् चेत् द्रक्ष्यामः। अथवा ईषदिति पृथकपि कर्तुं शक्नुमः। ईषद् असमाप्तौ, ईषदिति अव्ययं भवति न्यूनार्थे, ईषद् असमाप्तौ इत्येवमपि अत्र वक्तुं नास्ति क्लेशः, इत्थमपि वक्तुं शक्नुयामः। ततः अग्रे तत्र उच्यते ईषदसमाप्तिविशिष्टे अर्थे। अस्तु, सूत्रार्थः वक्ष्यते, ततः पूर्वम् अत्र किं किम् अनुवर्तते इत्यपि द्रष्टव्यं। परञ्च अपि च द्वितीयं यत् पदं वर्तते कल्पप्देश्यदेशीयरः इत्यस्यापि विग्रहः खलु ज्ञेयः। कल्पप् च देश्यश्च कल्पप् च देश्यश्च देशीयर्च कल्पप्देश्यदेशीयरः इतरेतरयोगद्वन्द्वः समासः अत्र भवति। तिङश्च इति सूत्रमनुवर्तते। तद्धिताः प्रत्ययः ज्ञाप्रातिपदिकात्, तद्धिताः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् समर्थानां प्रथमाद्वाये तस्मात् च वा एते अधिकाराः अत्र लभ्यन्ते। समीचीनं। सूत्रार्थः द्रष्टव्यः। व्याख्यात्रा किम् उच्यते तत् पश्यामः। ईषदसमाप्तिविशिष्टे अर्थे विद्यमानात्, एवं खलु, असमाप्तिः, ईषत् असमाप्तिः इति अर्थः वर्तते। ईषत् असमाप्तिः, एवं खलु, अर्थात् किञ्चित् न्यूनता इत्येव अर्थः। अर्थविस्तारः इतोपि उदाहरणे भविष्यति। कथयति ईषदसमाप्तिविशिष्टे अर्थे, नाम ईषदसमाप्तिसहिते अर्थे, नाम अथवा ईषदसमाप्तियुक्ते अर्थे, नाम ईषदसमाप्ति इति यः अर्थः अस्ति एतादृशे अर्थे विद्यमानात् सुबन्तात्, अस्मिन् अर्थे यत् सुबन्तं विद्यमानं वर्तते तस्मात् स्वार्थे कल्पप् देश्य देशीयर एते प्रत्ययाः स्युः। नाम ईषदसमाप्त्यर्थस्तु तत्र गम्यमानः एव भवति, परन्तु सः अर्थः प्रातिपदिके अन्वयं भजते। अतः प्रातिपदिकस्य ईषदसमाप्त्यर्थः यदा विवक्षितः भवति तादृशे अर्थे गम्यमाने स्वार्थे प्रकृते एते प्रत्ययाः भवन्ति इति भावः। नाम ईषदसमाप्त्यर्थोपेतः यः स्वार्थः तस्मिन् एते प्रत्ययाः भवन्ति। नाम स्वार्थातिरिक्तः ईषदसमाप्त्यर्थोऽपि अत्र कश्चन भवति इति भावः। समीचीनम्। अग्रे कथयति विद्वत्कल्प इति, नाम उदाहरणानि द्रष्टव्यानि सन्ति। तत्र मूले उक्तं खलु ईषद् ऊनः विद्वान् विद्वत्कल्पः इति। एवं खलु, नाम यः किञ्चित् न्यूनः विद्वान् वर्तते, एवं खलु, नाम पूर्णतया विद्वता येन न प्राप्ता वर्तते, किञ्चित् न्यूनः विद्वान् यः वर्तते, तादृशः कश्चन, सः विद्वत्कल्पः इत्युच्यते। कथयति, तदेव व्याख्याता कथयति ईषन्न्यूनवैदुष्यवान् इत्यर्थः, यस्य वैदुष्यं किञ्चित् न्यूनं भवति इति। एवं किल। अग्रे कल्पप् प्रत्ययपक्षे इतोपि उदाहरणं कथयन्नस्ति ग्रन्थकारः। यशस्कल्पम् कथयति असम्पूर्णं यशः इत्यर्थः। यशस् इति शब्दात् कल्पप् प्रत्ययः भवति, असम्पूर्णः यशः इति भवति। कथयति अग्रे सोपदादौ इति सत्वं, नाम यशस् इति सकारस्य ऋत्वं, ततः विसर्गः, पुनः विसर्गस्य अत्र सोपदादौ इत्यनेन सत्वमेव भवति इति भावः।
एवं किल। अतः यशस्कल्पम् इति रूपं तत्र सिद्धं भवति। असम्पूर्णः यशः नाम ईषन्यूनः ईषन्यूनं यशः वा इति, असम्पूर्णं यशः। अग्रे उच्यते यजुष्कल्पम्, असम्पूर्णं यजुरित्यर्थः। ईषद असमाप्तिः वर्तते। क्व काचित् कथमेवं प्रयोगः सिद्ध्यते, अर्थात् काचित् मातृका स्यात्, मेन्युस्क्रिप्ट्, पाण्डुलिपिः यजुर्वेदस्य। सः यजुर्वेदः सम्यक् पूर्णः न स्यात्, तत्र अन्ते विद्यमानाः केचन द्वित्राः अध्यायाः न स्युः तत्र। एवं खलु। तस्मात् तत्र तेषाम् अध्यायानाम् अभावे इदं यजुः असम्पूर्णं वर्तते। अतः तस्मिन् अर्थे नाम ईषदसमाप्त्यर्थे अत्र कल्पप्रत्ययः यजुष्कल्पम् इति भवति। कथयति इणश्शः इति षत्वम्, इणः परतः विद्यमानस्य विसर्गस्य षत्वं भवति। एवं खलु। यजुस् इत्यत्र तदेव सकारस्य रुत्वं भवति, विसर्गः भवति, तस्य विसर्गस्य षत्वाद्वारा इणश्शः इति रूपं लभ्यते, यजुष्कल्पम् इति रूपं सिद्धं भवति। अग्रे कथयति विद्वद्देश्यः, मूले पश्यन्तु, विद्वद्देश्यः, विद्वद्देशीयः, पचति कल्पम् अस्तु। आदौ देश्यप्रत्ययपरतः देशीयप्रत्ययपरतः अपि उदाहरणं क्रमशः उपस्थापयन् अस्ति ग्रन्थकारः, तदपि पश्यामः। कथयति विद्वद्देश्यः, कथयति असम्पूर्णवैदुष्यवान् इत्यर्थः इति। तदेव अस्य अर्थः पूर्वमपि नाम ईषन्न्यूनवैदुष्यवान् इत्येव स एव अर्थः अत्र वर्तते। नाम सम्पूर्णं वैदुष्यं नास्ति यस्य, सः। यतः समाने एव अर्थे ते प्रत्ययाः वर्तन्ते, अतः समीचीनम्। एवं विद्वद्देशीयः, मूले उक्तं खलु विद्वद्देशीयः मानवः, ईषदूनः विद्वान् इत्येव सर्वत्र विग्रहः अत्र कर्तव्यः। देशीयर् इत्यस्य देशीय इति अवशिष्यते। विद्वत् देशीय तकारस्य तदेव जष्ट्वात् दकारः लभ्यते, जष्ट्वेन दकारः लभ्यते, विद्वद्देशीय। तथा नास्ति अत्र वसुस्रंसु ध्वंस्वनुडुहान्तः इत्यनेन सकारस्य विद्वस् इति मूलतः खलु शब्दः, तस्य सकारस्य स्थाने दकारादेशः क्रियते। अतः विद्वद् देशीय, विद्वद्देशीयः इति उदाहरणं च तत्र सिद्धं भवति। एवं खलु। व्याख्याता कथयति अत्र सर्वत्र स्वार्थिकाः प्रकृतितः लिङ्गवचनान्यनुवर्तन्ते इति वचनात् प्रकृतिलिङ्गत्वं बोध्यम्। इदं वचनं भाष्ये स्यात्, वार्तिकत्वेन पठितं स्यात्, अथवा अग्रे इदं वचनम् आगच्छेत् कदाचित्। तर्हि कोऽर्थः? स्वार्थिकाः प्रकृतितः लिङ्गवचनान्यनुवर्तन्ते, नाम स्वार्थिकाः प्रत्ययाः ये भवन्ति तेषां तदेव लिङ्गं तदेव च वचनं भवति। यल्लिङ्गं यद्वचनं प्रकृतेः भवति, नाम येभ्यः याभ्यः प्रकृतिभ्यः स्वार्थिकाः प्रत्ययाः तत्र विहिताः भवन्ति। वयं जानीमः, वयम् अस्मिन्नेव अध्याये स्वार्थिकानां प्रत्ययानाम् अध्ययनम् आरब्धवन्तः स्मः, यद्यपि स्वार्थिकप्रकरणम् अग्रे पृथक्तया वक्ष्यते। एवं खलु। अग्रे कथयति पचति कल्पम् इति, अस्य एव सूत्रस्य अन्यदपि उदाहरणमस्ति खलु, पचति कल्पं। तत्र कथयति असम्पूर्णा पाकक्रिया इत्यर्थः। नाम या पाकक्रिया न सम्पन्ना वर्तते, सम्पूर्णता न गता वर्तते, तादृशी पाकक्रिया पचति कल्पं, नाम ईषदसमाप्तिः तत्र निश्चयेन भवेदेव। कथयति पचति रूपम् इतिवत् लिङ्गवचननिर्वाहः इति। नाम अत्रापि यथा पचति रूपम् इत्यत्र प्रकृतेः लिङ्गवचनं यद् वर्तते,
नैव नैव अत्र तथा नास्ति। तत्र उक्तं खलु पचतो रूपं पचन्ति रूपम् इत्यत्र च न द्विवचन बहुवचने तिङा एव द्वित्वबहुत्वयोः उक्तत्वात्। अतः बहुवचने अपि प्रकृतेपि बहुवचने तत्र पचन्ति रूपं द्विवचने पचतो रूपं नैव कल्पं पचन्ति कल्पं द्विवचने तत्र पचतः कल्पम् एवं खलु पचतश्कल्पम् इति स्यात् वा कल्पप्रत्यये परतः न तथा न स्यात् इणः परकत्वं नास्ति। अतः पचतः कल्पम् इति उपधमानीयत्वं वा प्रयोक्तव्यम् अथवा पचतः कल्पम् इति वा वक्तव्यं तत्र। एवं खलु नाम कल्पबन्तस्य नाम कल्पप्रत्ययान्तानाम् अथवा एतदन्तानां प्रत्ययान्तानां तत्र नाम एतत् प्रत्ययान्तानां पदानां तत्र द्विवचनत्वं बहुवचनत्वं न भवति इति कल्पबन्तानाम् एकवचनमेव तत्र गृह्यते इति यथा पचतो रूपं पचन्ति रूपम् इत्यत्र पठितं तद्वत् अत्रापि भवति इति भावः। एवं किल अग्रे उच्यते एवं वृषभकल्पः इयं गौः इत्यादावपि प्रकृतिलिङ्गत्वं बोध्यम्। एवं किल वृषभकल्पत्वं नाम वृषभशब्दात् कल्पप्रत्ययः यदि वर्तते तर्हि तत्र पुंलिङ्गता भवति। यथा विद्वत्कल्पः इति साधितं तद्वत् वृषभकल्पः इत्यपि भविष्यति ईषदसमाप्त्यर्थे। अतः प्रकृतितः एव तत्र लिङ्गव्यवस्था अस्माभिः ज्ञातव्या। कुतः स्वार्थिकाः प्रकृतितः लिङ्गवचनानि अनुवर्तन्ते इति वचनत्वात्। इदं वार्तिकवचनम् अग्रिमप्रकरणे कदाचित् उपस्थितं स्यात्। अन्यथा भाष्यादिषु किमपि वार्तिकत्वेन इदं वचनं पठितं स्यात्। अनुपदमेव स्पष्टं भवतु। अग्रे कथयति क्वचित् स्वार्थिकाः प्रकृतितः लिङ्गवचनान्यनुवर्तन्ते इति। नाम स्वार्थिकप्रत्ययाः ये भवन्ति ते क्वचित् प्रकृतितः लिङ्गम् अपि वचनम् अपि इति उभयम् अनुवर्तन्ते। लिङ्गवचनान्यनुवर्तन्ते इति वचनात् गुडकल्पाद्राक्षा इत्यादौ प्रकृतिलिङ्गातिक्रमः प्रकृतिलिङ्गेः प्रकृतेः लिङ्गस्य च अतिक्रमः नाम अतिक्रमणं भवति। अत्र प्रकृतिवत् लिङ्गवचनं नास्ति। एवं खलु किमुक्तं क्वचित् स्वार्थिकाः प्रकृतितः लिङ्गवचनानि अनुवर्तन्ते क्वचित् अनुवर्तन्ते इति सर्वत्र न इति भावः। क्वचिता अयमर्थः ग्राह्यः अतः कृत्वा एव गुडकल्पाः इत्यत्र गुडशब्दात् खलु कल्पप्रत्ययः विहितः। गुडशब्दः पुंसि अथवा नपुंसकलिङ्गे स्यात् स्त्रीलिङ्गे तु नास्ति। तथापि कल्पा इति टाबन्तः प्रयोगः तत्र दृश्यते श्रूयते। स च प्रयोगः द्राक्षा इत्यस्य विशेषणभूतः। तर्हि नाम प्रकृतिवदेव लिङ्गवचनानि अथवा लिङ्गं यदि भवेत् तर्हि तत्र गुडकल्पाः द्राक्षा इति भवेत्। यद्यपि गुडकल्पाद्राक्षाः इत्यादौ अपि वक्तुं शक्नुयुः केचन भोः अत्र शाकल्यलोपः शाकल्यलोपद्वारा विसर्गश्रवणं नास्ति अन्यथा गुडकल्पाः इत्येव अत्र वर्तते परन्तु तथा नास्ति। प्रसङ्गं दृष्ट्वा अत्र ज्ञायते गुडकल्पा इति द्राक्षा इत्यस्य विशेषणत्वेन टाबन्तः एव प्रयोगः प्रयुक्तः वर्तते। अपि च सूत्रां वक्तुं न शक्यते नाम शाकल्यलोपः अत्र जातः वर्तते। कुतः यतोहि गुडकल्पाः द्राक्षेत्यादौ इति न कथयेत् तर्हि गुडकल्पा द्राक्षा इत्यादौ तर्हि कथयेत् नैव बहुवचनत्वं यदि स्यात् गुडकल्पा द्राक्षाः इत्यादौ इति कथयेत्।
परन्तु द्राक्षेत्यादि नाम द्राक्षा इत्यादि इत्यत्र एकवचनं कृतवान् नाम तर्हि अत्र टाबन्तः एकवचने एव द्राक्षाशब्दः स्वीकृतः वर्तते। अस्य एकवचनस्य टाबन्तस्य द्राक्षा इत्यस्य शब्दस्य एव गूढकल्पा इति यद् विशेषणं स्वीकृतं तद् टाबन्तम् अस्ति, अर्थात् स्त्रीलिङ्गे वर्तते। तेन ज्ञायते क्वचित् स्वार्थिकाः प्रकृतितः लिङ्गवचनान्यनुवर्तन्ते, सर्वत्र न, क्वचित् ग्रहणात् क्वचिदेव, नाम केषुचित् प्रयोगेषु। अन्यत्र विशेषणस्य लिङ्गमपि कल्पवाद्यन्ताः एते शब्दाः गृह्णन्ति इति भावः। एवं खलु कथयति, एतत् सर्वं भाष्ये स्पष्टम्। इदं सर्वमपि तत्र महाभाष्ये ग्रन्थे स्पष्टं कृतं वर्तते इति। समीचीनम्। ततः एतावान् विषयः अत्र एतत् सूत्रगतः सम्पन्नतां गतः। स्पष्टतायै अत्रापि अतिरिक्ताः केचन विचाराः व्याख्यात्रा उक्ताः, येषां च विचाराणाम् अपेक्षा आवश्यकता अग्रिमेषु प्रकरणेषु अथवा अग्रिमेषु सूत्रेषु अस्माकं भविष्यति। किं स्वार्थिकाः प्रकृतः लिङ्गवचनान्यनुवर्तन्ते, क्वचित् स्वार्थिकाः प्रकृतः लिङ्गवचनान्यनुवर्तन्ते इत्यपि अस्ति, नाम क्वचित्कारोऽपि दृश्यते। अतः कोऽर्थः, सर्वत्र न इति भावः। अस्तु, अग्रे सूत्रम् अस्ति, विभाषासुपो बहुच पुरस्तात्तु इति। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। विभाषा इत्यस्ति एकं पदं, प्रथमा विभक्तेः एकवचनान्तम् इदं पदं भवति। तदनन्तरं सुपः, सुपः इति तत्र षष्ठ्यन्तं पदं भवति। षष्ठ्यन्तं सुपः पुरस्तात्, सत्यं षष्ठ्यन्तं स्वीकर्तव्यं स्यात् इति अहं चिन्तयामि। अस्तु, पश्यामः। पञ्चम्यन्तं वा षष्ठ्यन्तं वा इति अचिरेण ज्ञातं भविष्यति। भवतु। बहुच् इति अग्रिमं पदं भवति। इदं पदं प्रथमान्तं भवति। पुरस्तात् इति अव्ययं भवति। तु इति तु षष्ठ्यन्तं भवति, क्षन्तव्यः, तु इति तु अव्ययपदं भवति। आहत्य कति पदानि? विभाषा सुपः बहुच पुरस्तात्, 4 पदानि अस्मिन् सूत्रे वर्तन्ते। समीचीनम्। व्याख्याता कथयति, ईषदा समाप्तौ इत्यनुवर्तते। अर्थात् ईषदा समाप्तौ कल्पदेशे देशीयरः, एतस्मात् ईषदा समाप्तौ इत्यस्य अनुवर्तनं भवति। ततः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इत्यपि अनुवर्तते, परन्तु तस्य अत्र परश्च इति व्यवस्थायाः अत्र बाधः भविष्यति। नाम परश्च इति कथयति, प्रातिपदिकात् परतः एव प्रत्ययः भवति, न अत्र तु किञ्चित् अन्यदेव भविष्यति। सम्यक्, समर्थानां प्रथमाद् वा इत्यस्मात् वा इत्यस्य अनुवर्तनं प्रकृते भवितुमर्हति, यतोहि पक्षे वाक्यमपेक्षितं खलु। प्रत्ययस्तु एकस्मिन् पक्षे अपेक्षितः, क्वचिदेव नित्यता भवति, परन्तु प्रकृते तु विकल्पेन पक्षे वाक्यमपि सम्भवत्येव। अस्तु, अग्रे कथयति व्याख्याता, ईषदा समाप्तिविशिष्टः इति। एवं खलु सूत्रार्थः कृतः। मूले पश्यामः, ईषदसमाप्तिविशिष्टे अर्थे सुबन्तात् बहुज् वा स्यात्, नाम सुबन्तात् बहुज् इति प्रत्ययः विकल्पेन भवति ईषदसमाप्तिविशिष्टे अर्थे गम्यमाने। एवं खलु, ईषदसमाप्तिः इत्येतस्य च अर्थः अस्माभिः ईषदसमाप्तौ कल्पदेशे देशीयरौ इत्यत्र पठितः। तस्मिन् अर्थे यानि यानि उदाहरणानि सम्भवन्ति तेषाम् उदाहरणानामपि अत्र अस्माभिः सिद्धिः कृता। एवं खलु, ततः
सूत्रार्थः अवलोकनीयः। ईषदसमाप्तिविशिष्टे अर्थे सुबन्तात् बहुच वा स्यात् स च प्रागेव न तु परतः। परश्च इति नियमस्य बाधः अत्र भवति। नाम प्रकृते पुरस्तात्तु इति साक्षादुक्तं खलु। पुरस्तात्तु इति वचनानुरोधेन परतः प्रत्ययः न भवति। एतावता अस्माभिः सर्वत्रापि प्रत्ययः परतः कृतः, परन्तु एकः एव प्रत्ययः तादृशः अस्ति यः परतः न भवति, सः पूर्वं भवति, नाम प्राग् भवति। आगमास्तु अस्माभिः दृष्टाः, ते यस्य उक्ताः भवन्ति तस्य आद्यवयवत्वेन तिष्ठन्ति, किञ्च अयम् अवयवत्वेन न तिष्ठति। प्रत्ययः कदापि अवयवत्वेन न तिष्ठति, सः तु भिन्नः एव भवति। आगमाः ये भवन्ति ते तु अवयवत्वेन खलु तिष्ठन्ति, मित्रवत् आगत्य तिष्ठन्ति, एवं खलु। अतः प्रागेव न तु परतः इति। तर्हि सुबन्तात् बहुच्, नाम बहुच् इति एषः प्रत्ययः अस्ति। एषः चित् प्रत्ययः अस्य बहु इति अवशिष्यते। एकः बहुशब्दः उकारान्तः अपि वर्तते, विशेष्यनिघ्नः। पुंसि तस्य रूपाणि बहुः, बहवः, बहु बहवः इत्येवं रीत्या। स्त्रीलिङ्गे बाह्वादिभ्यश्चित्तेन ङीपि सति बाह्वी, बह्वी, बह्व्यौ, बह्व्यः इत्यादीनि च रूपाणि सिद्ध्यन्ति। नपुंसकलिङ्गे तु बहु, बहूनि, बहूनि इत्यादीनि रूपाणि मधुवत् सिद्ध्यन्ति। एवञ्च प्रकृते पुरस्तात् भवति, न तु परतः। तद् व्याख्याता अपि कथयन्नस्ति अत्र प्रागेवेति। सूत्रे तुशब्दः अवधारणे इति भावः। नाम तुशब्दः यः सूत्रे पठितः वर्तते सोऽयं शब्दः अवधारणार्थे भवति इति। समीचीनम्। अग्रे कथयति बहुपटुरिति उदाह्रियते तत्र। कोऽर्थः? पटुशब्दात् सुबन्तात् प्राग् बहुचि कृते न विग्रहः कथं कर्तव्यः इति चेत् ईषदूनः पटुः, ईषद् न्यूनः पटुः, पूर्णतया पटुर्न, ईषद् न्यूनः पटुः। पटुशब्दात् सुबन्तात् प्राग् बहुचि कृते प्रातिपदिकावयवत्वात् सुपो लुकि समुदायात् पुनः सुबुत्पत्तिः इति। प्रातिपदिकावयवत्वात् प्रकृते सुपः लुकि सति समुदायात् सुबुत्पत्तिः तत्र पुनः भवति इति भावः। एवं किल। तर्हि प्रातिपदिकं किं वर्तते तत्र? नैव, सुबन्तं किं वर्तते अत्र? पटुः। सुबोधातु प्रातिपदिकयोः इत्यस्य लुक् भवति जानीमः। प्रातिपदिकं किं वर्तते? पटु। तस्य समुदायात्, नाम तत्र बहुचि यः अस्ति सः प्रागेव प्रवर्तते। सुबन्तात् प्राग् इत्युक्तं खलु बहुचि कृते। तर्हि प्रातिपदिकात् पूर्वं बहुच जातः, बहुचः बहु इति अवशिष्यते, बहुपटु इति जातम्, एवं खलु। ततः सुपोलुकि समुदायात् पुनः सुबुत्पत्तिः, समुदायात् अत्र सुबुत्पत्तिः भवति। तत्र बहुपटु सु प्रत्ययः सस्य ऋत्वविसर्गे सति बहुपटुः इति रूपं तत्र सिद्धं भवति। समीचीनं। कथयति अग्रे, न च तद्धितान्तत्वाभावात्। आम्, मूले यः प्रयोगः साधितः खलु बहुपटुः इति, सः प्रयोगः तु सिद्धः। एवमेव ईषदसमाप्तिविषये अयं बहुच् प्रत्ययः अन्यत्रापि प्रयोक्तुं शक्यः, अत्रैव प्रयोक्तव्यः इति नास्ति। अन्योपि सः शब्दः अत्र अस्माभिः गृहीतुं शक्यः। एवं खलु। एतावता उक्त्वा, यद्यपि अयं विकल्पेन भवति, कः बहुच् प्रत्ययः, अत्र अन्येपि प्रत्ययाः अस्माभिः पठिष्यन्ते। यथा कल्पप् इति प्रत्ययः वर्तते, तत्पक्षे पटुकल्पः इत्यपि उदाहरणम् अस्माभिः अग्रे साधयिष्यते। परन्तु ततः पूर्वं
प्रकृते पटुशब्दविषये नाम बहुच् प्रत्ययविषये नाम पटुशब्दात् शब्दस्य यः बहुच् प्रत्ययः विहितः प्रातिपदिकात् पूर्वं तद्विषये उच्यमानं वर्तते। आं तर्हि तत्र सुपः इत्यत्र पञ्चमी विभक्तिः एव भवति इत्यपि विषयः आदौ अत्र स्पष्टी भवति। सूत्रार्थः कृतः पश्यन्तु। ईषदसमाप्तिविषये ईषदसमाप्तिविशिष्टे अर्थे सुबन्तात् इत्युक्तं नाम अयं बहुच् सुबन्तात् भवति इति। एवं खलु। तर्हि सुबन्तात् इति पञ्चम्यन्तं श्रूयते इति कृत्वा सुपः इति सूत्रे पञ्चम्यन्तमेव वर्तते। आम्, सुबन्तात् परतः न भवति, पूर्वं पुरस्तात् आगत्य तिष्ठति इति अर्थस्तु सूत्रे एव बहुच् पुरस्तात् इति अव्ययद्वारा अस्माकं कृते बोध्यते। समीचीनम्। अग्रे कथयति व्याख्यातारम् अनुसरामः। पटुशब्दात् सुबन्तात् प्राग् बहुचि कृते प्रातिपदिकावयवत्वात् सुपो लुकि समुदायात् पुनः न स उत्पत्तिः इति। एवं किल। पूर्वं तु तत्र उदाहरणं तु अस्माभिः साधितं बहुपटुः इति। ततः अग्रे इदम् उच्यमानं वर्तते। बहुशब्दात् सुबन्तात् नाम सुबन्तात् प्राक् बहुचि कृते प्रातिपदिकावयवत्वात् प्रातिपदिकावयव भूतः भवति इति कृत्वा सुपो लुकि यः पटुशब्दात् सुप् विहितः वर्तते, यः विहितः आसीत् तस्य सुपो लुकि समुदायात् पुनः सुमुत्पत्तिः। बहुपटु इति यः समुदायः वर्तते एतस्मात् पुनः अत्र सु उत्पत्तिः भवति। अर्थात् कोऽभिप्रायः बहुचिति प्रत्ययः यः अस्माभिः कृतः वर्तते। एवं किल। सः बहुच् इति प्रत्ययः अपि सुबन्तादेव भविष्यति, परन्तु सुबन्तं यद् वर्तते तस्य सुबन्तस्य पुरस्तात् आगत्य एषः बहुच् स्थास्यति इति तु अस्ति, परन्तु एतेन पुरस्तात् आगत्य स्थातव्यं यदि तथा अपि तत्र केनचन सुबन्तेन भाव्यम्। अत्र पटुशब्दः स्वीकृतश्चेत् सः पटुशब्दः सुबन्तः तत्र भवेत् इति। एवं खलु। अतः एकवारं नाम प्रथमपर्याये सुप्रत्ययः यः भवति तत्र तद्धितोत्पत्त्यर्थं कारणीभूतः पटुः इत्यत्र तस्य एकवारं लोपः भवति। सुपो धातुप्रातिपदिकयोः इत्यनेन पुनश्च सुबुत्पत्तिः जायते। तदनन्तरं समुदायात् नाम बहुच् पटु बहुच् इत्यनयोः यः समुदायः वर्तते कः बहुपटु, तस्मात् समुदायात् पश्चात् एकदेशविकृतन्यायं पुरस्कृत्य सुबुत्पत्तिः भवति। अतः बहुपटु सुप्रत्ययः सस्य ऋत्विसर्गे सति बहुपटुः इति रूपं सिद्धं भवति। सम्यक्। इतः अग्रे उच्यमानं वर्तते। न च तद्धितान्तत्वाभावात् समासत्वाभावाच्च पुनः सुब्विशिष्टस्य प्रातिपदिकत्वाभावात् कथमिह लुगिति वाच्यम् इति। एवं खलु। इदानीं सुपः लुक् कर्तव्यः केन भवति? सुपो धातु प्रातिपदिकयोः इत्यनेन सूत्रेण खलु सुपः लुकं कुर्मः, वा न वा? अतः तत्रैविदमुच्यमानं वर्तते। नाम इदानीं नाम तद्धितान्तत्वाभावात् कथ्यते। नाम बहुच तत्र पटु सु प्रातिपदिकात् पूर्वं बहुच् इत्यवस्थायां सु इत्यस्य सुप्रत्ययस्य तद्धिते तत्र किमित्युच्यते? तद्धितान्तात् अयं सुप्रत्ययः नास्ति। तद्धिते यः अस्ति सः तु पटु एतस्मात् पूर्वं वर्तते। एवं खलु। न च तद्धितान्तत्वाभावात् नाम तद्धितान्तत्वमेव अस्य नास्ति इति कृत्वा समासत्वाभावाच्च
समासोऽपि नास्ति। अत्र तु बहुचितिप्रत्ययः वर्तते, प्रातिपदिकं तु न गृहीतं वर्तते। समासत्वाभावाच्च पूर्वोत्पन्नसुविशिष्टस्य पूर्वम् उत्पन्नः यः सुप् प्रत्ययः नाम तद्धितोत्पत्त्यर्थं यः सुप् अत्र प्रयुक्तः वर्तते तस्य प्रातिपदिकत्वाभावात् नाम प्रातिपदिकत्वं तु न भवति खलु, कृत्तद्धितसमासाश्च इत्यनेन खलु प्रातिपदिकत्वं वक्तव्यं। तर्हि प्रातिपदिकत्वं कथं भवति? कथमिह लुक् इति वाच्यं? तर्हि प्रकृते लुक् कथं वा भवति इति बहुपटु इत्यस्मात् पश्चात् नाम पुनः सुबुत्पत्त्या अस्य पदत्वसम्पादनाय पुनः यः सुप् अत्र उत्पादितः वर्तते तस्य सुपः लुक् न खलु भविष्यति केन? तद्धितसमासाश्च इत्यनेन। यतोहि तद्धितान्तत्वं वा अपेक्षितं, समासघटितत्वं वा अपेक्षितम्, अथवा कृतप्रत्ययान्तता वा अपेक्षिता। अत्र तु तद्धितोत्पत्ति नाम प्रकृते तद्धितोत्पत्तिरेव नास्ति, नाम तद्धितान्तत्वमेव नास्ति। तर्हि तद्धितान्तस्य सुपः लुक् कथं स्यात्? यतः तद्धितः अन्ते नास्ति, स तु पूर्वं गत्वा स्थितः बहुच् इति। तर्हि प्रकृते स्वधातुप्रातिपदिकयोः इत्यनेन कथं लुक् इति प्रश्नः क्रियते। लुक् इति वाच्यं कथयति अर्थवत् इत्यनेन तस्य प्रातिपदिकसत्वात् नाम अर्थवत् धातुरप्रत्ययः प्रातिपदिकम् इतः समाधानोच्यमानं वर्तते इत्यनेन प्रातिपदिकसत्वात् नाम अर्थवत्वं तु किमपि अस्ति एव खलु, अतः अर्थवत्वाद् वा अत्र प्रातिपदिकत्वम् अस्माभिः अङ्गीकर्तव्यं खलु। कथयति प्रातिपदिकत्वसत्वात् नाम प्रातिपदिकत्वस्य अत्र विद्यमानता वर्तते एव, समासान्तत्वं नास्ति चेदपि। कथयति पटुरित्यस्य पूर्वोत्पन्नसुप् प्रत्ययान्तत्वे अपि एवं खलु, पूर्वोत्पन्नसुप् प्रत्ययान्तत्वे अपि नाम पूर्वं यः सुप् आसीत् सः पुनः इदानीं समग्रात् पदात् यः अत्र उत्पन्नः वर्तते। बहुपटुरिति समुदायस्य प्रत्ययान्तत्वाभावात् प्रत्ययग्रहणे यस्मात् सः विहितस्तदादेर्ग्रहणात् इति। एवं खलु पुनः पश्यामः अर्थवत् इत्यतः आरभ्य। तत्र आदौ उक्तं कृत्तद्धितसमासाश्च इत्यनेन प्रातिपदिकसंज्ञा न भवति। कुतः? यतोहि तद्धितान्तः नास्ति एषः सुप्। यश्च तद्धितः सः तु पटु एतस्य आदौ आगत्य स्थितः वर्तते। एवं खलु, अतः एषः सुप् तादृशः नास्ति यस्य अन्ते तद्धितः स्यात्। एषः स्वयमेव सर्वान्ते वर्तते। तर्हि अस्य लोपः कथं? तत्रैविधमुच्यते अर्थवद् इत्यनेन तस्य प्रातिपदिकसत्वात् नाम अस्तु कृतद्धितसमासाश्च इत्यनेन एव प्रातिपदिकसंज्ञा कर्तव्या इति नास्ति खलु। अर्थवत्वम् अस्य शब्दस्य अस्ति एव। पुनः तद्धितप्रत्ययकरणद्वारा तु इतोपि अत्र अर्थभेदः जातः वर्तते। नाम कथञ्चित् अर्थभेदः तु अस्ति एव, अर्थवत्वम् अस्ति एव खलु। अर्थवत्वे सति अर्थवत् धातुरप्रत्ययः प्रातिपदिकम् इत्यनेन सूत्रेण तत्र प्रातिपदिकसंज्ञा भवति वक्तव्या। समीचीनं। ततः अत्र उक्तं प्रातिपदिकसत्वात् पटुरित्यस्य पूर्वोत्पन्नसुप् प्रत्ययान्तत्वे अपि एवं खलु। नाम पूर्वम् उत्पन्नः यः सुप् तद्धितार्थं यः उत्पन्नः सुप् प्रत्ययान्तत्वेपि बहुपटुरिति समुदायस्य प्रत्ययान्तत्वाभावात् नाम सः पटु इत्यस्य कृते तस्य सुबन्तत्वं भवति सुपः, न तु बहुपटु इत्यस्य कृते सुबन्तत्वं भवति। यत् बहुपटुशब्दात् सुबन्तं न विहितं, पटुशब्दात् सुबन्तं विहितं, तस्मात् सुबन्तात् तद्धितोत्पत्तिः कृता, परन्तु प्रकृते बहुचिति तद्धितः तस्मात् न जातः, परन्तु प्रातिपदिकं यद् वर्तते तस्य पूर्वं गत्वा स्थितः इति। एवं किल? बहुपटुरिति समुदायस्य प्रत्ययान्तत्वाभावात् प्रत्ययग्रहणे यस्मात् स विहितस्तदादेस्तद्ग्रहण प्रत्ययग्रहणे यस्मात् स विहितस्तदादेरेव ग्रहणात्। एवं खलु। प्रत्ययग्रहणे यस्मात् विहितः तदादेस्तदन्तस्य ग्रहणं
प्रकृतिः नाम प्रत्ययः अत्र कस्मात् विहितः वर्तते, पटु इत्यस्मात् विहितः वर्तते, तर्हि तदादेः अपि ग्रहणं भविष्यति। एवं खलु। अतः प्रकृते सुप्रत्ययादिः यः पटुः वर्तते तस्यापि ग्रहणं भविष्यति। अतः प्रकृते प्रातिपदिकत्वम् अस्ति एव। प्रातिपदिकत्वम् अस्ति यदि तर्हि सुबोधातुप्रातिपदिकयोः इत्यनेन सूत्रेण सुब्लुक् अपि कर्तव्य एव इति भावः। सम्यक्। अग्रे कथयति न चैवं सति कृत्तद्धितिति समासग्रहणं व्यर्थमिति वाच्यम्। कृत्तद्धितसमासाश्च इत्यस्मिन् सूत्रे समासग्रहणं व्यर्थम् अस्ति इति न च तत्र वक्तव्यम्। समीचीनं। कुतः न वक्तव्यं तत् कथयति अग्रे। पदघटितसङ्घातस्य चेत् प्रातिपदिकसंज्ञा नाम तर्हि तु कृत्तद्धितसमासश्च इत्यत्र समासग्रहणं व्यर्थं खलु। तदादेः ग्रहणमिति यदि कुर्मः तर्हि समासे अपि तदादेः ग्रहणं भवितुमर्हति खलु, वा न वा। अन्ते यद् वर्तते तस्यैव तदादित्वम् आदाय तस्मादेव सुबुत्पत्तिं कृत्वा तस्यैव सस्यऋत्वे विसर्गे सति अस्तु सिद्धं रूपं, तर्हि समासग्रहणं व्यर्थम् इति न कथनीयं। कुतः न कथनीयं तदेव कथयति। पदघटितसङ्घातस्य चेत् समुदायस्य पूर्वोत्पन्नसुविशिष्टस्य कथं प्रातिपदिकत्वम् असमासत्वादिति वाच्यं। नैव मया अग्रे गतं पुनः वदामि। पदघटितसङ्घातस्य चेत् प्रातिपदिकसंज्ञा तर्हि समासस्य एव इति नियमार्थत्वात्। एवं खलु। पदघटितसङ्घातः नाम पदघटितसमूहः तस्य यदि प्रातिपदिकसंज्ञा तर्हि समासस्य एव भवति इति नियमः वर्तते। अन्यथा वाक्यस्यापि प्रातिपदिकसंज्ञया तत्र अनिष्टता भवति। सा च अनिष्टता अस्माभिः पूर्वं कृत्तद्धितसमासाश्च इत्यत्र समासग्रहणप्रयोजनप्रपञ्चनवेलायां विस्तरेण पठितम्। एवं खलु। अग्रे कथयति न चैवं सति प्रकृते बहुपटुरिति समुदायस्य पूर्वोत्पन्नसुबविशिष्टस्य कथं प्रातिपदिकत्वम् असमासत्वादिति वाच्यं। नाम अत्र तु समासः नास्ति। एवं खलु। अतः प्रातिपदिकत्वम् अत्र कथं कृत्तद्धितसमासाश्च इति यद्यपि उक्तमस्ति पूर्वम् अर्थवद्धातुरप्रत्ययः प्रातिपदिकम् इत्यनेन प्रातिपदिकत्वम् उच्यताम् इति कथयति। यत्र सङ्घाते पूर्वभागः पदं तस्य चेत् प्रातिपदिकसंज्ञा तर्हि समासस्य एव इति नियमशरीराभ्युपगमात् इति प्रागुक्तं न विस्मर्तव्यम् इति। एवं खलु। नाम समासग्रहणं तु भोः नाम प्रकृते प्रातिपदिकत्वम् अस्ति इति न वक्तव्यं। कुतः? यत्र सङ्घाते पूर्वभागः पदं तत्र चेत् प्रातिपदिकसंज्ञा तर्हि समासस्य एव भवति। नाम समासग्रहणस्य प्रयोजनं भिन्नम् अस्ति। भवता अत्र प्रातिपदिकसंज्ञा वक्तव्या चेत् अर्थवदधातुप्रत्ययः प्रातिपदिकम् इत्यनेन प्रातिपदिकसंज्ञा निर्वाहयितुं शक्यते खलु। अतः अन्यतरस्य अपायः यः कोऽपि नास्ति। नाम समासग्रहणं व्यर्थं वर्तते इति नास्ति। समासग्रहणे कृते सति प्रकृते बहु पटु इत्यत्र समासः नास्ति अतः प्रातिपदिकसंज्ञा न भवति इत्यपि न वक्तव्यं। कुतः? समासग्रहणस्य स्वकीयस्थले प्रयोजनं वर्तते, अत्र अर्थवत्वं वर्तते, अर्थवत्वादेव प्रातिपदिकत्वम् अत्र स्वीकरोतु इति आशयः। समीचीनं। ततः यद्यपि अयं सर्वो विचारः मूलेनोक्तः तथापि अध्येतुः मनसि इमाः शङ्काः जायेरन् इति कृत्वा आसां शङ्कानां परिहाराय अत्र यत्तं ग्रन्थकर्त्रा व्याख्यात्रा, मूले तु न व्याख्यात्रा, व्याख्यातृग्रन्थकर्त्रा अग्रे उच्यते। अत्र समर्थानामिति वाग्रहणादेव सिद्धे विभाषाग्रहणं न च इति इत्यनेन आरम्भः अस्ति। न च समर्थानामिति वाग्रहणादेव सिद्धे विभाषाग्रहणं व्यर्थमिति वाच्यं। वा न वा? इतः अस्याः पङ्क्तेः समन्वयेन पूर्वकम् अग्रिमपाठे वयं पठामः।
अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु प्रागिवीयप्रकरणस्यास्य अयं तत्र नवमः पाठः अस्माकं क्रमे सम्पन्नः भवति। नमः सर्वेभ्यः श्रोतृभ्यः।